अथ चतुर्थः सर्गः। स निर्जित्य पुरीं लङ्कां श्रेष्ठां तां कामरूपिणीं विक्रमेण महातेजा हनुमान् कपिसत्तमः अद्वारेण महावीर्यः प्राकारमवपुप्लुवे निशिलङ्कां महासत्त्वो विवेशकपिकुञ्जरः प्रविश्य नगरीं लङ्कां कपिराजहितङ्करः चक्रेऽथ पादं सव्यं च शत्रूणां स तु मूर्धनि प्रविष्टः सत्त्वसम्पन्नो निशायां मारुतात्मजः स महापथमास्थाय मुक्तपुष्पविराजितम् ततस्तु तां पुरीं लङ्कां रम्यामभिययौ कपिः हसितोत्कृष्टनिनदैस्तूर्यघोषपुरस्कृतैः वज्राङ्कुशनिकाशैश्च वज्रजालविभूषितैः गृहमेधैः पुरी रम्या बभासेद्यौरिवाम्बुदैः प्रज्ज्वालतदालङ्कारक्षो गणगृहैः शुभैः सिताभ्रसदृशैश्चित्रैः पद्मस्वस्तिकसंस्थितैः वर्धमानगृहैश्चापि सर्वतः सुविभूषितैः तां चित्रमाल्याभरणां कपिराजहितङ्करः राघवार्थे चरन् श्रीमान् ददर्श च ननन्द च भवनाद्भवनं गच्छन् ददर्श कपिकुञ्जरः विविधाकृतिरूपाणि भवनानि ततस्ततः शुश्रावरुचिरं गीतं त्रिस्थानस्वरभूषितम् स्त्रीणां मदनविद्धानां दिवि चाप्सरसामिव शुश्रावकाञ्चीनिनदं नूपुराणां च निःस्वनम् सोपाननिनदांश्चापि भवनेषु महात्मनाम् आस्फोटितनिनादांश्च क्ष्वेडितांश्च ततस्ततः शुश्रावजपतां तत्र मन्त्रान् रक्षो गृहेषु वै स्वाध्यायनिरतांश्चैव यातु धानां ददर्शसः रावणस्तव संयुक्तान् गर्जतो राक्षसानपि राजमार्गं समावृत्य स्थितं रक्षोगणं महत् ददर्श मध्यमे गुल्मे राक्षसस्य चरान् बहून् दीक्षितान् जटिलान् मुण्डान् गोजिनाम्बरवाससः दर्भमुष्टिप्रहरणानग्निकुण्डायुधांस्तथा कूटमुद्गरपाणींश्च दण्डायुधधरानपि एकाक्षानेकवर्णांश्च लम्बोदरपयोधरान् करालान् भुग्नवक्त्रांश्च विकटान् वामनांस्तथा धन्विनः खड्गिनश्चैव शतघ्नीमुसलायुधान् परिघोत्तमहस्तांश्च विचित्रकवचोज्ज्वलान् नातिस्थूलान्नातिकृशान्नातिदीर्घातिह्रस्वकान् नातिगौरान्नातिकृष्णान्नातिकुब्जान्नवामनान् विरूपान् बहुरूपांश्च सुरूपांश्च सुवर्चसः पताकिनश्च ध्वजिनो ददर्श विविधायुधान् शक्तिवृक्षायुधांश्चैव पट्टिशाशनिधारिणः क्षेपणीपाशहस्तांश्च ददर्श स महाकपिः स्रग्विणस्त्वनुलिप्तांश्च वराभरणभूषितान् नानावेशसमायुक्तान्यथा स्वैरचरान् बहून् तीक्ष्णशूलधरांश्चैव वज्रिणश्च महाबलान् शतसाहस्रमव्यग्रमारक्षं मध्यमं कपिः रक्षोऽधिपतिनिर्दिष्टं ददर्शान्तः पुराग्रतः स ददा तद्गृहं दृष्ट्वा महाहाटकतोरणम् राक्षसेन्द्रस्य विख्यातमद्रिमूर्ध्नि प्रतिष्ठितम् पुण्डरीकावतंसाभिः परिखाभिः समावृतम् प्राकारावृतमत्यन्तं ददर्श स महाकपिः त्रिविष्टपनिभं दिव्यं दिव्यनादविनादितम् वाजिह्रेषितसङ्घुष्टं नादितं भूषणैस्तथा रथैर्यानैर्विमानैश्च तथा हयगजैः शुभैः वारणैश्च चतुर्दन्तैः श्वेताभ्रणिचयोपमैः भूषितैरुचिरद्वारं मत्तैश्च मृगपक्षिभिः रक्षितं सुमहावीर्यैर्यातु धानैः सहस्रशः राक्षसाधिपतेर्गुप्तमाविवेशगृहं कपिः स हेमजाम्बूनदचक्रवालं महार्हमुक्तामणिभूषितान्तम् परार्ध्यकाला गुरुचन्दनार्हं स रावणान्तः पुरमाविवेश
इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुंदरकांडे चतुर्थः सर्गः।